श्री एकदंत शरणागति स्तोत्र सदात्मरूपं सकलादिभूत ममायिनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशमभेदभेदादिविहीनमाद्यम् हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः। समाधिसंस्थं हृदि योगिनां प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूत स्वमायया संरचितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः। स्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसंस्थं तमेकदन्तं शरणं व्रजामः। ततः स्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगद्वै समानरूपं युभयत्र संस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः। तदेव स्वप्नं तपसा गणेश सुसिद्धरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया तेन त्वया हृदि स्थं तथा सुसृष्टं जगदंशरूपं विभिन्नजाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः। तदेव जाग्रद्रजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः। सदैव सृष्ट्वा प्रकृतिस्वभावा तदन्तरे त्वं च विभासि नित्यं धियः प्रदाता गणनाथ एकस् तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्यास् तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः। यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञप्यापः प्रवहन्ति नद्यः स्वतीर्थसंस्थाश्च कृतः समुद्रस् तमेकदन्तं शरणं व्रजामः।
यदाज्ञया देवगणा दिविस्था ददान्ति वै कर्म फलानि नित्यं यदाज्ञया शैलगणाः स्थिरा वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुर् यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः यदन्तरे संस्थितमेकदन्तस्तदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यस्तमेकदन्तं शरणं व्रजामः सुयोगिनो योगबलेन साध्यं प्रकुर्वते कः स्तवनेन स्तौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः श्रीऋणहरगणेशस्तोत्रम् सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवं सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे हिरण्यकशिप्वादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्यां गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फडन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः ॐ गणेशऋणं छिन्दी वरेण्यं हुं नमः फट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः एकविंशतिसङ्ख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत् बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत् अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्यमावर्तनात् सम्यग् वाञ्छितं फलमाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः सदात्मरूपं सकलादिभूतं ममायिनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः अनन्तचिद्रूपमयं गणेशमभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं
तमेकदन्तं शरणं व्रजामः समाधिसंस्थं हृदि योगिनां यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः स्वबिम्बभावेन विलासयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः त्वदीयवीर्येण समर्थभूत स्वमायया संरचितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः स्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसंस्थं तमेकदन्तं शरणं व्रजामः ततः स्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगद्वै समानरूपं युभयत्र संस्थं तमेकदन्तं शरणं व्रजामः तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः तदेव स्वप्नं तपसा गणेश सुसिद्धरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः त्वदाज्ञया तेन त्वया हृदि स्थं तथा सुसृष्टं जगदंशरूपं विभिन्नजाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः तदेव जाग्रद्रजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः सदैव सृष्ट्वा प्रकृतिस्वभावा तदन्तरे त्वं च विभासि नित्यं धियः प्रदाता गणनाथ एकस् तमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्यास्तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः यदाज्ञया भूमिजले त्रसस्थे यदाज्ञप्यापः प्रवहन्ति नद्यः स्वतीर्थसंस्थाश्च कृतः समुद्रस्तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणा दिविस्था ददान्ति वै कर्मफलानि नित्यं यदाज्ञया शैलगणाः स्थिरा वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुर् यदाज्ञयाग्निर्जठरादिसंस्थः
यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः। यदन्तरे संस्थितमेकदन्तस्तदाज्ञया सर्वमिदं विभाति। अनन्तरूपं हृदि बोधकं यस्तमेकदन्तं शरणं व्रजामः। सुयोगिनो योगबलेन साध्यं प्रकुर्वते कः स्तवनेन स्तौति। अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः। श्रीऋणहरगणेशस्तोत्रम्। सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवं। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकशिप्वादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्यां गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। फडन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दी वरेण्यं हुं नमः फट। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् क्षणमासं प्रियतां व्रजेत्। बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत्। अस्यैवायुतसंख्याभिः पुरश्चरणमीरितं लक्ष्यमावर्तनात् सम्यग् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। सदात्मरूपं सकलादिभूतं ममायिनं सोऽहमचिन्त्य बोधम्। अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशमभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः। समाधिसंस्थं हृदि योगिनां यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै
तमेकदन्तं शरणं व्रजामः त्वदीयवीर्येण समर्थभूता स्वमायया संरचितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः स्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसंस्थं तमेकदन्तं शरणं व्रजामः ततः स्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगद्वै समानरूपं युभयत्र संस्थं तमेकदन्तं शरणं व्रजामः तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः तदेव स्वप्नं तपसा गणेश सुसिद्धरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः त्वदाज्ञया तेन त्वया हृदि स्थं तथा सुसृष्टं जगदंशरूपं विभिन्नजाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः तदेव जाग्रद्रजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः सदैव सृष्ट्वा प्रकृतिस्वभावा तदन्तरे त्वं च विभासि नित्यं धियः प्रदाता गणनाथ एकस् तमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्यास्तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः यदाज्ञया भूमिजले त्रसस्थे यदाज्ञप्यापः प्रवहन्ति नद्यः स्वतीर्थसंस्थाश्च कृतः समुद्रस्तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणा दिविस्था ददान्ति वै कर्मफलानि नित्यं यदाज्ञया शैलगणाः स्थिरा वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः यदन्तरे संस्थितमेकदन्तस्तदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यस्तमेकदन्तं शरणं व्रजामः सुयोगिनो योगबलेन साध्यं प्रकुर्वते कः स्तवनेन स्तौति अतः प्रणामेन सुसिद्धिदोस्तु
तमेकदन्तं शरणं व्रजामः। श्रीऋणहरगणेशस्तोत्रम् सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकशिप्वादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्यां गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। फडन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दी वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् क्षणमासं प्रियतां व्रजेत्। बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत्। अस्यैवायुतसंख्याभिः पुरश्चरणमीरितं लक्ष्यमावर्तनात् सम्यग् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। सदात्मरूपं सकलादिभूतं ममायिनं सोऽहमचिन्त्य बोधम्। अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशमभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः। समाधिसंस्थं हृदि योगिनां यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूता स्वमायया संरचितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः। स्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसंस्थं
तमेकदन्तं शरणं व्रजामः ततः स्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगद्वै समानरूपं युभयत्र संस्थं तमेकदन्तं शरणं व्रजामः तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः तदेव स्वप्नं तपसा गणेश सुसिद्धरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः त्वदाज्ञया तेन त्वया हृदि स्थं तथा सुसृष्टं जगदंशरूपं विभिन्नजाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः तदेव जाग्रद्रजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः सदैव सृष्ट्वा प्रकृतिस्वभावा तदन्तरे त्वं च विभासि नित्यं त्यः प्रदाता गणनाथ एकस् तमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्यास् तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञप्यापः प्रवहन्ति नद्यः स्वतीर्थसंस्थाश्च कृतः समुद्रस् तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणादिविस्था ददान्ति वै कर्मफलानि नित्यं यदाज्ञया शैलगणाः स्थिरा वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुर् यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः यदन्तरे संस्थितमेकदन्तस्तदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यस्तमेकदन्तं शरणं व्रजामः सुयोगिनो योगबलेन साध्यं प्रकुर्वते कः स्तवनेन स्तौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः श्रीऋणहरगणेशस्तोत्रम् सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवं सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं
शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे हिरण्यकशिप्वादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्यां गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फडन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः ॐ गणेश ऋणं छिन्दी वरेण्यं हुं नमः फट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् क्षणमासं प्रियतां व्रजेत् बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत् अस्यैवायुतसंख्याभिः पुरश्चरणमीरितं लक्ष्यमावर्तनात् सम्यग् वाञ्छितं फलमाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः।